ङ्गम् हरेः पुलकभूषणमाचरयन्ति भृङ्गाङ्गलेव मुकुलाभरणम् तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीया माङ्गल्य मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधी वदने मुरारेः ते मत्रपाप्रणिहितानि गता गतानि मालादृशोर्वधुकरीव महोत्पलेया तामे श्रियम् दिशतु सागरसम्भव मेलिताक्षमधिगं यमुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीकपक्ष्मृतम् भूत्ये भवे मम भुजम् बाह्वन्तरेमभुजितश्रुतकौतुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालया काला मुदालि ललितो रतिकैकभागे धाराधरे स्फुरसि यातडिदङ्गनेव मातुः समस्तजगताम् महलीय मूर्तिः भद्राणि मेदिशतु भागवनन्दनायाः प्राप्तम् पदम् प्रथमतः खलु यत्र भावात् मानेयभाजि मधुमाथिनिमन्मथेन मय्या पतेत् तदिहमथरमीक्षणार्थम् मन्दालकं च मकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकमुरविदृशोऽपिशीलतोमीक्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमतयोप्रियया दयाद्रदृष्ट्या श्रिविष्टपपदम् सुलभम् लभन्ते दृष्टिप्रहृष्टकमलोदर दीर्तिविष्ठा पुष्टिम् कृशिष्टममव पुष्करविष्टरायाः

शाकम्भरीति सतिशेखर वल्लभे स्थितिपलय के लिषु संस्थितायै तस्यैरवत्रिभुवनै जगुरोत्तरु श्रुत्यै नमोत्तु शुभगम्